अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्वेदार्थसंग्रहे शाङ्करमतसंक्षेपरूपः भागः क्रमप्राप्तः चतुर्थः वर्गः। इतः प्राक् भगवतः पूर्णपुरुषोत्तमस्य वैभवप्रतिपादनपराः श्रुतयः नाम श्रुतिवाक्यानि सर्वाण्यपि परमपुरुषस्य भगवतः अनंत कल्याण गुणान् निगदति एवंच तस्य अंतरात्मत्वं तन्निखिल नियमन स्वरूपं प्रपंचस्यास्य तत्तनुरूपत्वं तच्छरीररूपत्वं च उपपादयन्ति इति अब्रवीत्। इदानीं तेषामेव श्रुतिवाक्यानां सामानाधिकरण्येनैव विद्यमानानां च एतेषां वाक्यानाम् अद्वैतपरत्वेन रूपेण अन्यार्थप्रतिपादकत्वेन रूपेण व्याख्यानादिकं ये कुर्वन्ति तदत्र उपपादयति। तस्य वैभवप्रतिपादनपराणामेषां सामानाधिकरण्यादीनां विवरणे प्रवृत्ताः केचन निर्विशेषज्ञानमात्रमेव ब्रह्म तच्च नित्यमुक्तस्वप्रकाशस्वभावमपि तत्त्वमस्यादिसामानाधिकरण्यावगतजीवैक्यं ब्रह्मवाज्ञं बाध्यते ब्रह्मैव इति स्यात्। ब्रह्मैव अज्ञं बध्यते मुच्यते च। तत्र प्रिण्टिङ्ग् मिस्टेक् मुद्रणदोषः। ब्रह्मैव इति स्यात्। ब्रह्मैवाज्ञं बध्यते मुच्यते च निर्विशेषचिन्मात्रातिरेकी शेषितव्याद्य अनन्तविकल्पास्पदम् ईशितव्याद्यनन्तविकल्पास्पदस्वरूपं कृत्स्नं जगत् मिथ्या कश्चिद् बद्धः कश्चिन्मुक्तः इति यं व्यवस्था न विद्यते। इतः पूर्वं केचन मुक्ताः इत्ययमर्थोऽपि मिथ्या। एकमेव शरीरं जीववत् निर्जीवानीतराणि शरीराणि तच्छरीरं किमिति न व्यवस्थितम्। आचार्यो ज्ञानोपदेष्टा मिथ्या शास्त्रप्रमाता च मिथ्या शास्त्रं च मिथ्या शास्त्रजन्यं ज्ञानं च मिथ्या एतत्सर्वं मिथ्याभूतेनैव शास्त्रेणावगम्यते इति वर्णयन्ति। तस्य नाम परमपुरुषस्य परमात्मनः नाम सदादिशब्दवाच्यस्य परमात्मनः पुरुषोत्तमस्य श्रुतयः वैभवं प्रतिपादयन्ति। तस्य परमपुरुषस्य परमात्मनः
महिमाम् उपवर्णयन्ति, स्तोत्रं कुर्वन्ति। स्तोत्रं नाम गुणिनिष्ठगुणाभिधानं स्तुतिः। गुणिनि परमपुरुषे विद्यमानानामेव गुणानाम् अभिधानं करोति। तदीयं सामर्थ्यं, तदीया शक्तिः, तत्स्वरूपम् इत्यादिकमेव उपवर्णयन्ति श्रुतयः। परन्तु केचन तेषामेव वाक्यानां, केषां वैभवप्रतिपादनपराणामेव एतेषां वाक्यानां ये परं केचन विवरणे प्रवृत्ताः। वाक्यानि कीदृशानि? सामानाधिकरण्यानि एव, सामानाधिकरण्यवाक्यानामेव, समानविभक्तिकवाक्यानामेव। तत्त्वमसि, अयमात्मा ब्रह्म, अहं ब्रह्मास्मि, ऐतदात्म्यमिदं सर्वम् इत्यादीनि यानि सामानाधिकरण्यवाक्यानि वर्तन्ते, तेषां च एतेषां सामानाधिकरण्यादीनां च विवरणे प्रवृत्ताः केचन अद्वैतिनः, शाङ्कर, यादव, भास्करादयः अनेके। इतेते किमर्थम्? एते किमुपवर्णयन्ति? प्रवृत्ताः केचन एतद् ब्रह्म इत्याकारकं यद्वर्तते तत्र महिमा नास्ति, वैभवो नास्ति, गुणो नास्ति, विशेषः नास्ति। नाम तत् निष्प्रकारं, निर्गुणं, निर्वैभवपूरितं, वैभवरहितं, तत् महिमारहितं तत्। अतः तद्ब्रह्म निर्विशेषं ब्रह्म। तर्हि ब्रह्मणः स्वरूपं किं? ज्ञानमात्रं ब्रह्म, ज्ञानस्वरूपं ब्रह्म। परन्तु ज्ञानरूपगुणः तस्मिन् नास्ति। निर्विशेष चिन्मात्रं, चित् नाम ज्ञानं, चैतन्यं, चैतन्यस्वरूपं ब्रह्म। चैतन्यस्वरूपे तस्मिन् न हि ज्ञानं वर्तते। अतः स सर्वज्ञः, सर्वशक्तः इत्यादिरूपेण उपपाद्यमानं यद्यद् वर्तते तत्सर्वमपि मिथ्याभूतमेव, अविद्यमानमेव। परमपुरुषे विशेषो नास्ति। अविद्यमानत्वात् तत् परं ब्रह्म निर्गुणं, निर्विशेषम्। अतः एतेषां वाक्यानां सामानाधिकरण्यानां च प्रतिपादने प्रवृत्ताः केचन किं वदन्ति? निर्विशेषज्ञानमात्रमेव ब्रह्म। तर्हि एते चेतनाः वर्तन्ते खलु, बद्धाः, मुक्ताः, नित्याः इत्यादयः, ते सर्वेपि तस्मादेव आगताः खलु। स एव खलु तस्मादागताः, तस्मिन्नेव विशेषणरूपेण विद्यमानाः इत्यादिरूपेण ज्ञायते खलु इति चेत् तत्किमपि स्वरूपं नास्ति। विद्यमानमेव एकमेव तत्त्वं, बद्धमुक्तनित्यादिरूपेण किमपि नास्ति। जीवोऽपि नास्ति, जीवः इत्येवं रूपेणापि किमपि नास्ति। प्रकृतितत्त्वमपि किमपि परिदृश्यमानं नास्ति। एतत् सर्वमपि मिथ्याभूतमेव। पश्यन्तु, प्रपञ्चः मिथ्याभूतः। कथं मिथ्याभूतः इति चेत् इदानीं पश्यन्तु, यथा वर्तते तथा श्वः न भवति, परश्वः तथा न भवति। कश्चन विकारः परिवर्तनं तु तत्र भवत्येव। अस्मास्त्वपि पश्यन्तु, इदानीं यथा स्मः तथा वयं श्वः न भवामः। अस्मास्त्वपि कश्चन ज्ञाने सङ्कोचः, ज्ञाने विकासो वा भवत्येव। अतः वयं सर्वेपि तत्र यथा स्मः तथैव न भवामः। अस्मास्त्वपि परिवर्तनरूपेण पूर्वतनभावः न भवत्येव। इदं शरीरमपि प्रकृतितत्त्वमपि परिवर्तमानमेव भवति। अवयव उपचय अपचयादिनापि एतेषु विकारादिकं भवत्येव। यद्विकारास्पदं
तत्तु शाश्वतं कथमपि न भवितुमर्हति, नित्यं तु सर्वथा न। अतः जीवोऽपि न शाश्वतः, प्रकृतिरपि न शाश्वता। अतः किमपि विद्यमानमेव नास्ति, सर्वमपि अद्य नाश्वः अपगच्छत्येव। एषः जीवोऽपि न भवत्येव। अतः विद्यमानः कः इति चेत् सः परमपुरुषः, परं ब्रह्म, चैतन्यस्वरूपः, परमात्मा एक एव। स एव परमात्मादिशब्दैः श्रुतिषु वाच्यः। सः प्रकारवान् नास्ति, सः निष्प्रकारः एव, निर्विशेषः एव। तत्र योऽयं नित्यः मुक्तः इत्यादिरूपेण वर्तते, सः सर्वोऽपि मिथ्याभूतः। अतः वदति नित्यमुक्तस्वप्रकाशस्वभावमपि तत्त्वमस्यादि सामानाधिकरण्यावगत जीवैक्यं प्रतिपादयति। तत्र वदति खलु तत् त्वमसि इति, अयमात्मा ब्रह्म इति तेनैव ज्ञायते, सामानाधिकरण्येनैव ज्ञायते। तत् त्वमसि, त्वं तदसि इत्यर्थः। त्वं नाम जीवः, त्वं नाम जीवः, तदसि परं ब्रह्मासि, नाम त्वं परमात्मा एव। तर्हि एषः प्रपञ्चोऽपि परमात्मा एव, त्वमपि परमात्मा एव। अयमात्मा ब्रह्म इत्येव उच्यते, अयमात्मा ब्रह्मैव। इदानीं तु बद्धरूपेण ज्ञायते, परन्तु एषः आत्मा बद्धः नास्ति। कः? अयमात्मा तु परमात्मा एव। तर्हि अयमात्मा परमात्मा एव, त्वमपि परमात्मैव। इदानीं त्वमिति भाति खलु इति चेत् तदेव परं ब्रह्मण त्वद्रूपेण अत्र वर्तते, मद्रूपेण अत्र वर्तते, तद्रूपेण तत्र वर्तते। अयं प्रपञ्चरूपेणापि सः वर्तते। सः परमात्मा एव बन्धं प्राप्नोति। विद्यमानं तत्त्वम् एकमेव इति चेत् अन्यत् किमपि नास्ति इति चेत् एतत् सर्वं तत्त्वं किं परिदृश्यमानं वर्तते खलु इति चेत् परं ब्रह्मैव स्वयम् एकमेव परं ब्रह्म एवं रूपेण संसारं प्राप्नोति। संसारं कथमागतं? स्वीयया अज्ञानेन। अतः ब्रह्मैव स्वीयेन अज्ञानेन बध्यते, बन्धं प्राप्नोति, मुच्यते, मोक्षमपि प्राप्नोति, ऐक्यमपि प्राप्नोति, स्वस्वरूपेणापि अवतिष्ठते। अतः अन्ततो गत्वा विद्यमानं तत्त्वं एकमेव परं ब्रह्म स्वयं परमात्मा एव मुक्तरूपेण भवति, बद्धरूपेण भवति, नित्यरूपेण अपि भवति, एवञ्च प्रपञ्चरूपेणापि भवति, जडचेतनादिरूपेण अपि भवति। जीवः इति पदार्थः एव नास्ति, एव नास्ति। सः पदार्थः परं ब्रह्मैव, स्वयमेव परं ब्रह्म रामप्रियरूपेण अत्र वर्तते, सम्पत्कुमाररूपेण तत्र वर्तते, अन्यान्यस्वरूपेण अन्यथा अन्यथा सर्वत्रापि वर्तन्ते। अतः ब्रह्मैव स्वगत अज्ञानेन एवं रूपेण बन्धं प्राप्नोति इति तेषां मोहकम् इदं वचनम्। अतः एव वशन्तु वाक्यमपि तत् त्वमसि इत्येवं रूपेण, अयमात्मा ब्रह्म इत्येवं रूपेण, ऐतदात्म्यमिदं सर्वम् इत्यपि वचनमेव पश्यन्तु। इदं सर्वमपि तदात्मकं, तत्स्वरूपमेव, तदेव, तस्मात् भिन्नं नास्ति। इदं सर्वमपि तदेव एवं रूपेण परिणामं प्राप्य विद्यमानं वर्तते। यदा च सः परिणामः अपगच्छति, सः भ्रमः अपगच्छति, अज्ञानम् अपगच्छति, तदानीम् एकं भवति। यतोहि विद्यमानं तत्त्वमेव एकमेव, अन्यत् किमपि तत्त्वं नास्त्येव। तर्हि प्रपञ्चः दृश्यते खलु, भ्रमः। कथं भ्रमः? यथा शुक्तिका भ्रमः तथा भ्रमः। इदानीं त्वम् अहम् एषः तत् इत्यादि रूपेण व्यवहारः भवति। किञ्चित् कालानन्तरं भवानेव जानाति किमपि एतन्न भवत्येव। विद्यते किं? विद्यते एकमेव परं ब्रह्म, अन्यत् किमपि नास्ति। अतः यथा शुक्तिका भ्रमादिकं भवति तथा अयं प्रपञ्चभ्रमः।
अहं त्वं एषः इत्यादि भ्रमः, पत्नीपुत्रादि भ्रमः, शास्त्रमिति भ्रमः, शास्त्रस्य उपदेशं करोति इति भ्रमः, गुरुरिति भ्रमः भ्रमः। स्वीय अज्ञया तिरोहितं यथा आविर्भावो भवति यदा च ऐक्यज्ञानं भवति तदानीम् एतत् किमपि न भवति। एतादृशं ज्ञानमेव इदं शास्त्रमपि अविद्यमानं मिथ्याभूतं शास्त्रमपि उपपादयति। इदं रहस्यं किं वदति इति चेत् मिथ्याभूतं शास्त्रेणैव एतद् अवगन्तुं शक्यते। अतः त्वमपि मिथ्या, अहमपि मिथ्या, गुरुरपि मिथ्या, शास्त्रमपि मिथ्या, शास्त्रस्य उपदेशोऽपि मिथ्या, उपदेष्टापि मिथ्या, शास्त्रमपि मिथ्या। एतत् सर्वं मिथ्याभूतमिति मिथ्याभूतेनैव शास्त्रेण अवगम्यते। परब्रह्मेण अन्यत् किमपि नास्ति इति चेत् तद् रहस्यं कथं ज्ञातं भवता इति चेत् शास्त्रात् ज्ञातं। तो शास्त्रात् ज्ञातं चेत् मिथ्याभूतेन शास्त्रेणैव ज्ञातं। मिथ्याभूतः गुरुः उपदेशमकरोत्, मिथ्याभूतः अयं शिष्यः श्रवणमकरोत्, मिथ्याभूतः अयं शिष्यः प्रवृत्तिमकरोत्, मिथ्याभूतम् इदं पुस्तकं तत् प्रतिपादयति। शास्त्रग्रन्थोऽपि मिथ्या, शास्त्रमपि मिथ्या, निखिलमपि मिथ्याभूतम्। अतः स्पष्टयन्ति पश्यन्तु, ब्रह्मैव अज्ञं बध्यते मुच्यते। इदं ब्रह्मैव अज्ञं भूत्वा स्वीयेन अज्ञानेनैव बध्यते। अज्ञं ब्रह्म मुच्यते, बध्यते, अज्ञं ब्रह्म मुच्यते। परमपुरुषे किम् आगतं? किमपि नास्ति, तत्तु केवलं ज्ञानस्वरूपम्। अज्ञं ब्रह्म बुध्यते, स्वीय अज्ञानेन बध्यते, अज्ञानेन मुच्यते। तदज्ञानमपि मिथ्या, तदपि नास्ति। अतः स्पष्टयन्ति अत्र निर्विशेषचिन्मात्रातिरेकि ईशितव्या। चिन्मात्रं परं ब्रह्म एकमेव वर्तते, ईशः एक एव अस्ति। ईशितव्यं जगत् खलु, ईशितव्यम्, ईशितुं योग्यम् ईशितव्यम्। अहमपि ईशितव्यः, केन? ईशेन परमात्मना ईश्वरेण। ईशितव्यः अहम् एवञ्च जगत्, नाम चिदचिन्मिश्रं जगत् ईशितव्यम् इत्येवं रूपेण वदति खलु। अतः वदति निर्विशेषं चिन्मात्रं परं ब्रह्म यद् वर्तते तद्विना ईशितव्योऽयं प्रपञ्चः, चिदचिन्मिश्रः प्रपञ्चः मिथ्याभूतः नास्त्येव। अतः वदति ईशितव्य अनन्तविकल्पस्वरूपम्। ईश्वरेण ईशितव्यत्वेन रूपेण। अयम् ईश्वरः, ईश्वरेण ईशितव्यमिदम्, ईशितव्याः इमे चेतनाः। ईश्वरः स्वकीय ईशितृत्वगुणेन अस्य जगतः नियमनं करोति। इत्यादिकं यद् वर्तते तत् सर्वं कल्पनमेव, किमपि सर्वमपि। अतः स्पष्टयति अनन्तविकल्पस्वरूपं कृत्स्नं जगत् भिन्नभिन्नरूपेण विकल्पः योऽयम् ईशितव्यः यो वर्तते सः चेतनाचेतनरूपेण वर्तते। चेतनाः इमे प्रत्यगात्मानः, अचेतनम् एतत् प्रकृतिरूपेण विद्यमानं तत्तत्त्वम् एवं रूपेण अस्ति, प्रधानरूपेण वर्तते। तत् सत्त्वरुज रम रजस्तमो रूप प्रकृति गुणत्रय विशिष्टं। तस्मात् अहङ्कारः जायते, अहङ्कारात् पञ्चतन्मात्राणि जायन्ते, पञ्चतन्मात्रात् पञ्चभूतानि जायन्ते। इत्यादिरूपेण यद्यत् ईशितव्यस्य विकल्पादिकं क्रियते तत्सर्वमपि मिथ्याभूतं, किमपि नास्ति। केवलं ब्रह्मैव एवं रूपेण प्रकृतिरूपेण चेतनरूपेण अन्यान्यरूपेण स्वीयेन अज्ञानेन एवं रूपेण भवति। विद्यमानं तु तत्त्वम् ईशतत्त्वम् एकमेव। ईश इत्यपि नास्ति, तत् चित्तत्वम् एकमेव। चिन्मात्रं ब्रह्म, ज्ञानस्वरूपं ब्रह्म, तस्मिन् किमपि ईशितव्यम् इत्येवं रूपेणैव नास्ति चेत् ईशः किम्? अतः विद्यमानः एव ईशः एक एव, परमात्मा एक एव। ईशेत्यपि नास्ति सः तु केवलं ज्ञानस्वरूपः परमपुरुषः परमात्मा परं ब्रह्म एकमेव तत्त्वं तत्। अन्यत् सर्वमपि तस्मात् कल्पितं मिथ्याभूतमेव इदं जगत्।
कश्चित् बद्धः इत्युच्यते, कश्चित् मुक्तः इत्युच्यते, है न? केचन तु नित्यमुक्ताः, अनन्तगरुडविश्वक्सेनादयः इत्येवं रूपेण यदुच्यते, एतत् सर्वमपि केवलं परिकल्पनमेव, मिथ्याभूतमेव। कश्चित् बद्धः, कश्चित् विमुक्तः इति इयं व्यवस्था नास्त्येव। विद्यमानं तत्त्वमेव एकं चेत् व्यवस्था कथमायाति एतं बद्धः मुक्तः इत्यादि रूपेण? तत्सर्वमपि कल्पितमेव। स्वयं परमपुरुषः एवं रूपेण विस्तारं प्राप्नोति, स्वयं परमात्मा एकमेव भवति, एको भवति। यदा ऐक्यं प्राप्नोति तदानीम् एतत् सर्वमपि विस्तृतम् एकस्वरूपम् अभवत् इत्यर्थः इति। अतः इति इयं व्यवस्था न विद्यते। इतः पूर्वं केचन मुक्ताः इत्यपि मिथ्या। अस्मत्पूर्वाचार्याः सर्वेपि मुक्ताः, तत्र उपरिष्टात् लोके एव नास्ति। अतलवितलसुतलरसातलादिरूपेण योऽयं व्यवस्था वर्तते, शास्त्रादिषु उपपद्यमाना व्यवस्था, सापि नास्त्येव। तत्सर्वमपि केवलं परिकल्पितमेव। परमपुरुषेणैव एतत् सर्वमपि केवलं परिकल्पितं। स्वयं परमपुरुषः एव अतलवितलसुतलादिरूपेणापि एवं रूपेण बन्धितः, बद्धः इत्यर्थः। अतः वदति पूर्वं केचन मुक्ताः, इदानीं केचन मुक्ताः भविष्यन्ति इत्यादि व्यवस्थाया वर्तते, तदपि नास्ति, मिथ्याभूत इत्येवमर्थोऽपि मिथ्या। एकमेव शरीरं जीववत् विद्यमानं किम् इति चेत् एकमेव तत् परं ब्रह्म। एकमेव शरीरं जीववत् शरीरम्, अन्यत् शरीरं सर्वमपि निर्जीवं, जीवसहितम् इत्यादि इति नास्ति। यतोहि चेतनः एव एक एव। वयम् अचेतनाः इत्येवं रूपेण भिन्नाः न स्मः। वयं सर्वेपि केवलं तदीय अज्ञानेन परिकल्पिताः इत्यर्थः इति। निर्जीवानि इतराणि शरीराणि, तच्छरीरं किमिति? तत् इतराणि शरीराणि सर्वाणि निर्जीवानि, तर्हि तच्छरीरं कीदृशमिति चेत् तत्किमपि व्यवस्थितं नास्ति। इदम् इत्थम् एवम् इत्येवं रूपेण तत्कृते स्वरूपविशेषणमेव नास्ति इति चेत् तर्हि व्यवस्था कथं भवति? अतः तच्छरीरं किमिति कदापि किमपि व्यवस्थितं न भवति। परमपुरुषस्य परमात्मनः चिन्मात्रब्रह्मस्वरूपस्य उपदेशं करोति खलु कश्चन ज्ञानस्य आचार्यो उपदेष्टा इति मिथ्या। उपदेशं प्राप्नोति अयं शिष्यः इत्यपि मिथ्या। ज्ञानोपदेष्टा मिथ्या, शास्त्रप्रमाता। एते शिष्यान् सिद्धान् कुर्वन्ति, प्रमातृगणः आगतः, विद्यार्थिनः सिद्धाः, विद्वत्पुरुषाः अभवन् इत्यपि नास्ति। प्रमाता च मिथ्या, शास्त्रं च मिथ्या। शास्त्रजन्यज्ञानं भवति खलु, विकासो भवति खलु। एते जीवाः शास्त्रस्य अध्ययनं कुर्वन्ति, एते अध्ययनं कुर्वन्ति इति चेत् तदानीं तेषां ज्ञाने विकासो भवति खलु। यत् शास्त्रेण ज्ञानं जायते इत्येतदपि मिथ्या, तदपि नास्ति। शास्त्रजन्यज्ञानं च मिथ्या। एतत् कथं ज्ञातम्? एतत् सर्वमपि मिथ्याभूतेनैव शास्त्रेण अवगतं। मिथ्याभूतं यत् शास्त्रं वर्तते वेदवेदान्तादिकं, तस्मादेव एतत् सर्वं मिथ्याभूतम् इत्यपि अवगतम्। यावत्पर्यन्तं मिथ्याभूतम् इत्येवं रूपेण ज्ञानं न भवति तावत्पर्यन्तम् एवमेव परिभ्रमति। कः परिभ्रमति? अहं न, भवान् न, सः परमपुरुषः एव परिभ्रमति। केन? स्वीयेन अज्ञानेन। इत्यादिना शाङ्कराः केचन एतेषां वैभवप्रतिपादकश्रुतीनां विवरणे प्रवृत्ताः सन्तः उपपादयन्ति, वर्णयन्ति इति च प्रतिज्ञाय तस्मात् भिन्नाः केचन भास्कराः तदेव उपपादयन्ति। तदेव परं ब्रह्म निर्गुणं निर्विशेषम् इत्येव उपपादयन्ति। किञ्चित् भिन्नरूपेण ते उपपादनार्थं प्रवृत्ताः भवन्ति। तदपि अत्र सङ्गृह्य दर्शयति। भास्करमतस्य संग्रहं दर्शयति। अपरे तु इति ततोप्यग्रे अन्ये तु इति यादवप्रकाशस्य मतमपि सङ्गृह्य उपपादयति।
अपरे तु अपहतपाप्मत्वादि समस्तकल्याणगुणोपेतमपि ब्रह्म तेनैव ऐक्यावबोधेन केनचिदुपाधिना विशेषेण सम्बद्धं बध्यते मुच्यते च नानाविध मलरूपपरिणामास्पदं च इति व्यवस्थिताः अपरे तु एतदेव व्याख्यानं कुर्वन्ति ते किं चिन्तयन्ति श्रुतिः परमपुरुषस्य वैभवं प्रतिपादयति खलु तत् स्वीयेन अज्ञानेन एवं रूपेण प्रपञ्चरूपेण परिणतं भवति प्राप्नोति इति वदन्ति चेत् तस्मिन् सर्वज्ञत्वादिकं गुणादिकम् अस्ति खलु दोषो नास्ति इति वदति खलु श्रुतिः अपहरपाप्मा विजरो विमृत्युर्विशोको विजिघत्सो विपासः सत्यसङ्कल्पः इत्येवं रूपेण यत् गुणाष्टकम् उच्यते जीवस्य कृते ते गुणाः अष्टौ गुणाः परमपुरुषे अपि भवन्ति अपहतपाप्मा इति चेत् पाप्मा नास्ति दोषो नास्ति हेय प्रत्यनीकता आगच्छेदेव खलु तस्मिन् अतः एतस्मिन् निर्विशेषम् इत्येवं रूपेण ते शाङ्कराः वदन्ति परन्तु एते निर्विशेषमिति न वदन्ति विशेषसहितमेव इदं परमपुरुषे विशेषोऽस्ति अत एव सः परमात्मा अत एव सः ईश्वरः अत एव सः प्रपञ्चात् भिन्नः प्रपञ्चात् भिन्नरूपेण भाति इति अन्ये वदन्ति परन्तु भिन्नरूपेण विद्यमानः नास्ति परन्तु परमात्मा विशेषणैः विशिष्टः यतोहि श्रुतिर्वक्ति अपहतपाप्मा इत्यादिना अतः सविशेषमपि ब्रह्म सविशेषं ब्रह्म तस्मिन् गुणदोषः नास्ति परन्तु उपाधिना केनचित् उपाधिना संलग्नः बन्धं प्राप्नोति मुच्यते च इति एते यादवप्रकाशाः तेषामेव वैभवपराणां वाक्यानां प्रतिपादनं कुर्वन्तः विवरणं कुर्वन्ति अर्थसंक्षेपादिकं कुर्वन्ति तेनैव अवयवबोधेन परमात्मा एक एव परमात्मा विशेषः स च परमात्मा विशेषणैः विशिष्टः विशेषणैः विशिष्टः इति चेत् अज्ञः इति न वक्तुं शक्यते स्वीयेन अज्ञानेन बध्यते इति न अज्ञानमिति न वदति परन्तु अन्यत् शब्दं वदति एषः केनचित् उपाधिना उपाधिस्तु दोष एव भवति स्वगतदोषः नास्ति सः तस्मिन् समागतः दोषः अज्ञानमपि एक उपाधिभेदः एव उपाधिरेव खलु अतः एते केनचित् उपाधिना सम्बद्धः बध्यते मुच्यते च केचन केनचित् विशेषणेन केनचित् उपाधिविशेषेण दोषविशेषेण सम्बद्धं बध्यते मुच्यते च नानाविध मलरूप परिणामास्पदं च भवति नानाविध मलरूप परिणामास्पदं च तद् उपाधिसम्बन्धेन भवति तत्तु परब्रह्म सविशेषम् इत्येवं रूपेण एते के भास्कराः अङ्गीकुर्वन्ति तावता किञ्चिदिव एते श्रुतीनां कृते वैभवं महिमां उपवर्णनं स्वीकृत्य तदग्रेपि पुनः एतादृश अर्थसङ्क्षेपं केचन कुर्वन्ति नाम तेषामेव वैभवप्रतिपादनपराणां श्रुतीनां कृते व्याख्यानं विवरणम् अन्ये केचन एवं रूपेण व्यवस्थापयन्ति अपरे तु इदम् एतादृशम् इति व्यवस्थिताः नानाविध मलरूपपरिणामास्पदं च इति व्यवस्थिताः व्यवस्थितरीत्यापि ते एवं रूपेण उपपादयन्ति ततोऽप्यन्ये
यादवप्रकाशाचार्याः ये परं यादवप्रकाशाचार्याः पूर्वम् आचार्यस्य रामानुजाचार्यस्य गुरुरेव आसीत्। स एव अन्ततो गत्वा अग्रे तेषां शिष्यत्वमपि प्राप्य अन्तेवासिरूपेणापि भूत्वा तेषां परिचर्यायामपि भूत्वा अद्वैतिनः विशिष्टाद्वैतिनः अभवन्। आचार्यः अपि सः गुरुः यादवप्रकाशः अन्ततो गत्वा एतदनुयायी अभवत्। एवं रूपेण विद्यमानोऽपि तदीयं मतं तु अस्त्येव खलु तेन उपस्थापितम्। अतः तस्यापि संक्षेपं करोति, अर्थसंक्षेपं करोति। यादवप्रकाशाचार्याः अन्ये पुनः ऐक्यावबोधयाथात्म्यं वर्णयन्तः स्वाभाविक निरतिशय अपरिमितोदारगुणसागरं ब्रह्मैव सुर नर तिर्यक् स्थावर नारकी स्वर्गीय अपवर्गी चेतनैकस्वभावं स्वभावतो विलक्षणमविलक्षणञ्च वियदादि नानाविधमलपरिणामास्पदञ्च इति प्रत्यवतिष्ठन्ते। अन्ये केचन ये ते यादवप्रकाशीयाः किं वदन्ति? ऐक्यावबोधयाथार्थ्यमेव वदन्ति। नाम इदं निखिलमपि वेदान्तवाक्यजातं जीवब्रह्मणोः प्रपञ्चब्रह्मणोः ऐक्यमेव उपपादयन्ति इति वदन्ति। ऐक्यावबोध याथार्थ्यं यथार्थरूपेण जीव प्रपंच ब्रह्म प्रपंच ऐक्यमेव अवबोधयति इति उपवर्णयन्ति। उपवर्णयन्तः सन्तः किं वदन्ति? सत्यं भास्कराचार्यैः उक्तरीत्या ये परं महिमाः परमपुरुषे वर्तन्ते ते सन्ति। सः निर्गुणः नास्ति, निर्विशेषः नास्ति, सगुणः सविशेषः। केते विशेषाः? अपारकरुणाम्बुधिः अयम् अपरिमित उदारगुणसागरः। एते गुणाः तस्मिन् स्वाभाविकरूपेणैव वर्तन्ते। सः गुणाः सन्ति, ते गुणाः औपाधिकाः इत्येवं रूपेण अकथयत्। एते गुणाः सन्ति, ते गुणाः स्वाभाविकाः अपि गुणाः। एते स्वाभाविकाः निरतिशयाः, एते सर्वेपि अपरिमिताः अनन्ताः कल्याणगुणाः। तादृशगुणगणैः विशिष्टः अयं परमपुरुषः। स्वाभाविक अनवधिकातिशय आनन्दादिगुणगणैः विशिष्टमेव तत् परं ब्रह्म, विशिष्टमेव तत्परं ब्रह्म प्रपञ्चेन सह एकं भवति, ऐक्यं भवति। पुनः ऐक्यमेव उपपादयन्ति। नाम एतद् ऐक्यं स्वाभाविकमित्येव वदति। सुर नर तिर्यक् नारकी अपवर्गी चेतनस्वभावं, यत् चेतनैकस्वभावं स्वभावतः विलक्षणम् अविलक्षणञ्च। एतत् परं ब्रह्म एतादृशगुणगणसागरमेव परं ब्रह्म अनन्तप्रपञ्चरूपेणापि भवति। अनन्तप्रपञ्चरूपेणापि भवति इति चेत् कोऽर्थः? एतत् परं ब्रह्म एतद्रूपेणापि भवति, स्वस्वरूपेणापि वर्तते। अतः इदं परं ब्रह्म तस्मात् विलक्षणमपि अविलक्षणमपि। एतादृशगुणसागरत्वात् विलक्षणम्। एतद्रूपेणैव भवति, यतः अविलक्षणं, विलक्षणं नास्ति, विरुद्धलक्षणं नास्ति। अतः भिन्नमपि भवति, अभिन्नमपि भवति।
अतः जगद्ब्रह्मणोः भेदोऽपि अस्ति अभेदोऽपि अस्ति भेदोऽपि स्वाभाविकः अभेदोऽपि स्वाभाविकः इत्येवं रूपेण एते यादवप्रकाशाः उपवर्णयन्ति। यत् ब्रह्म जीवब्रह्मणोः ऐक्यमेव उपपादयति परन्तु एतस्मिन् गुणाः सन्ति अतः एषः तस्मात् भिन्नः तत्स्वरूपरूपेण भवति अतः सः परमात्मा अभिन्नः अभिन्नः अतः इदं परं ब्रह्म भेदाभेदस्वरूपम् इत्येवं रूपेण उपवर्णयति अयं यादवप्रकाशः। पुनः सुर नर तिर्यक् स्थावर नारकी स्वर्गी अपवर्गी चेतनैकस्वभावं तत्तच्चेतनैकस्वभावम् इदं परं ब्रह्म स्वभावतः एव चेतनात् विलक्षणं चेतनात् अविलक्षणं च अथवा विलक्षणम् अविलक्षणं च वियदादि नानाविधपरिणामास्पदं च वियदादि वियत् इति चेत् आकाशादि इत्यर्थः आकाशादि आकाशकालदिगात्मादिरूपेण एवं च पृथिव्यादिरूपेण च भिन्न भिन्न विविधस्वरूपेणापि परिणामपि एतत् परं ब्रह्मैव प्राप्नोति भिन्नमपि भवति अभिन्नमपि भवति। अतः श्रुतिरपि जगत् ब्रह्मणोः भेदमपि उपवर्णयति अभेदमपि उपवर्णयति अनेनैव ज्ञायते भेदोऽपि अस्ति अभेदोऽपि अस्ति। अतः एतत् परं ब्रह्म जगद्ब्रह्मणोः भेदोऽपि स्वाभाविकः अभेदोऽपि स्वाभाविकः इत्येवं रूपेण च अन्ये केचन एते यादवप्रकाशाः उपवर्णयन्ति नाम वैभवप्रतिपादनपराणामेव श्रुतीनाम् एतेषां विवरणं कुर्वन्तः अन्ये केचन यादवप्रकाशाः स्वमतस्य अर्थसंक्षेपम् इत्थं रूपेण कुर्वन्ति इति तदीयमतस्य संक्षिप्य एकम् उपपादनम् आचार्याः एव स्वतः आदौ कृत्वा येभिः सर्वैः अपि एवम् उच्यते परन्तु एतादृश अभेदोऽपि नास्ति भेदोऽपि नास्ति भेदाभेदोऽपि नास्ति केवलं प्रपञ्चेन सह भेदः एव वर्तते नाम जीवब्रह्मणोः भेदः एव श्रुतौ निगद्यते प्रपञ्चब्रह्मणोः अचिद्ब्रह्मणोः भेदः एव श्रुतौ निगद्यते। अतः श्रुतौ उच्यमानः यः अभेदः सः स्वाभाविकः नास्ति अपि तु अस्वाभाविकः एव। अतः अस्माकं दृष्ट्या अस्मत्कृते किं दर्शनं श्रुत्युक्तं दर्शनमिति चेत् दर्शनं भेद एव नः। अतः जगद्ब्रह्मणोः भेद एव जीवानामपि परस्परं भेदः चेतन पुरुषयोः प्रत्यगात्मनोः प्रत्यगात्म अचेतनयोः अपि भेदः इति अस्मत्कृते दर्शनं भेद एव। तत् भेदरूपं दर्शनम् अत्र कथम् उपपाद्यते इति चेत् वैभवप्रतिपादनपराः श्रुतयः कथम् एतादृशम् अर्थतत्त्वम् उपपादयन्ति इति अग्रे उपवर्णयति। तदानीं येभिः मतान्तरस्थैः यद्यद् अर्थविवरणादिकं कृतं तदर्थविवरणादिकं लिखितमपि श्रुत्युक्तक्रमेण अन्वितं न भवति इत्येतदपि अत्र उपदर्शयति। तत् कथमिति अग्रिमे वर्गे वयम् आलोकयामः। एकवाक्येन वक्तव्यं चेत् निर्विशेषन्मात्रं ब्रह्म इति शाङ्कराः सविशेषं ब्रह्म उपाधिना परिणामं प्राप्नोति इत्येवं रूपेण भास्कराः सविशेषं परं ब्रह्म भेदरूपेणापि प्रपञ्चरूपेणापि भवति ऐक्य अभिन्नरूपेणापि भवति इत्येवं रूपेण यादवाः इति। श्रीमते रामानुजाय नमः।